अनन्यचेता सततम् यो माम् स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः सततम् यः माम् स्मरति नित्यशः तस्य अहम् सुलभः पाता नित्ययुक्तस्य योगिनः अनन्यचेताः सततम् अनन्यचेताः सततम् स्मरति नित्यशः यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः नित्ययुक्तस्य योगिनः अनन्यचेता सतत यो मां स्मरति नित्यशः अनन्यचे तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः अनन्यचेता सततयो मां स्मरति नित्यशः अनन्यचेता सततै यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः अनन्यचेता सततयो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः अनन्यचेतासतैयो मां स्मरति नित्यशः तस्याहं सुलभः पार्थनित्ययुक्तस्य योगिनः